श्रीकृष्णार्पणमस्तु। अस्माभिकृतं पारायणं श्रीसद्गुरुचरणारविन्दार्पणमस्तु। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवनारायण नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व परमेश्वर। ॐ अच्युताय नमः, अनन्ताय नमः, गोविन्दाय नमः। ॐ अच्युताय नमः, अनन्ताय नमः, गोविन्दाय नमः। ॐ अच्युताय नमः, अनन्ताय नमः, गोविन्दाय नमः। ॐ अच्युतानन्दगोविन्देभ्यो नमः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ।